सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पाद शङ्करं लोकशङ्करम्। ऐश्वर्ये स्थितोऽपि प्रणतबहुफले यस्वयं कृत्तिवासाः कान्तासम्मिश्रदेहोऽपि अविषयमनसाम् यः पुरस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नम् जगदपि तनुभिः बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु स वः तामसीं वृत्तिमीशः। अत शिवानन्दनगरी स्तोत्रम्। कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपफलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्याम् अस्तोकत्रिभुवनशिवाभ्यां हृदि पुनर्भवाभ्याम् आनन्दस्फुरदनुभवाभ्यां नतिर्यम्। गलन्ति शम्भो त्वच्चरितसरितः किल्बिषरजो गलन्ति दीकुल्या सरलिषु पतन्ति विजयताम्। दिशन्ति संसारभ्रमण परितापोपशमनम् वसन्ति मच्चेतोर्भुवि शिवानन्दलहरी। त्रयैवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनम् जडाभारोदारं चलदुरगहारं मृगधरम् महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदिभजे। सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम्। हरिब्रह्मादीनामपि निकटभाजामसुलभम् चिरं याचे शम्भो शिव तव पदाम्भोजभजनम्। स्मृतौ शास्त्रे वैद्ये शकुनकविता गानपणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः। कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथितकृपया पालय विभो। घटो वा मृत्पिण्डोऽपि अणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरतिं घोरशमनम्। वृथा कण्ठक्षोभम् वहसि तरसा तर्कवचसा पदाम्भोजं शम्भो भज परमसौख्यं व्रजसुधी। मनस्ते पादाब्जे
निवसतु वचस्तोत्रपणितौ करौ चाव्यचायाम् श्रुतिरपि कथा कर्णनविधौ तव ध्याने बुद्धिर्नयनयुगलम् मूर्तिविभवे परग्रन्थान् कैर्वा परमशिवजाने परमतः यथा बुद्धिः रजतमिति काचाश्मनिमणिः जले पैष्ठे क्षीरम् भवति मृगतृष्णासु सलिलम् तथा देवभ्रान्त्या भ्रजति भवधन्यम् जडजनो महादेवेशं त्वाम् मनसि जनमत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थम् जगमतिः समप्यैकम् चेतः सरसिजम् उमानाथ भवने सुखेनावस्थातुम् जनैः न जानासि किमहो नरत्वम् देवत्वम् नगवनमृगत्वम् जगता पशुत्वम् कीटत्वम् भवतु विहगत्वादिजननम् सदा त्वत्पादाब्जस्मरण परमानन्दलहरी विहारासक्तम् चेत् हृदयमिगतिम् तेन वपुषा वटुर्वा गेही वा यदिरपि जटी वा तदितरो नरो वा यः कश्चिद्भवतु भव किं तेन भवति यदीयम् हृत्पद्मम् यदि भवदधीनम् पशुपते तदीयस्त्वम् शम्भो भवसि भवभारम् च वहसि गुहायाम् गेहे वा बहिरपि वने वा दृशिकरे जले वा वह्नौ वा वसतु वसते किं वद फलम् सदा यस्यैवान्तःकरणमपि शम्भो तव पदे चिदम् चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजन दूरे जडधिया भ्रमन्तम् मामन्धम् परमकृपया पातुमुचितम् मदन्यः को दीना तव कृपणरक्षातिमुनः त्वदन्यः को मामे त्रिजगति शरण्यः पशुपते प्रभुस्त्वम् दीनानाम् खलु परमबन्धुः पशुपते प्रमुख्योऽहम् तेषामपि किमुत बन्धुत्वमनयो त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यम् मदवनमियम् बन्धुसरणिः उपेक्षा नो चेत् किन्न हरसि भवध्यानविमुखाम् दुराशा भूयिष्ठाम् विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रम् न खलु सुवृत्तम् पशुपते कथम् वा निर्यत्नम् करणखमुखेनैव लुलितम् विरेञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरः चतुष्कम् संरक्ष्यम् सकलु भुवि दैन्यम् लिखितवान्
विचारः को वा माम् विशदकृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः फलाद्वा पुण्यानाम् मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम् कथम् पश्येयम् माम् स्थगयति नमः सम्भ्रमजुषा निलिम्पानाम् श्रेणिर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानाम् परमफलदो दिव्यपदवी वहन्तस्त्वन्मूलाम् पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यम् तव शिवमदाशा च कियती कदा वा मद्रक्षाम् वहसि करुणापूरितदृशा दुराशा भूयिष्ठे दुरदितगृहद्वारकटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासम् किं न व्यपनयसि कस्योपकृतये वदेयम् प्रीतिश्चेत् तव शिवकृतार्थाः खलु वयम् सदा मोहाटव्याम् चरति युवतीनाम् कुचगिरौ नटत्याशा शाखा स्फुटति झटिति स्वैरमभितः पालिन् भिक्षो मे हृदयमत्यन्तचपलम् दृढम् भक्त्या बद्धा शिवभवदधीनम् कुरु विभो धृतिस्तम्भाधाराम् दृढगुणनिबद्धाम् सगमनाम् विचित्राम् पद्माढ्याम् प्रतिदिवस सन्मार्गघटिताम् स्मरे मच्चेतः स्फुटकटुकीम् प्राप्य विशदाम् जय स्वामिन् सख्या शरशिवगणैः सेवित विभो प्रलोभाद्यैरर्थाहरणपरतन्त्रो धनिगृहे प्रवेशोद्युक्तः सन् ब्रह्मपति बहुधा तस्करपते इमम् चेतश्चोरम् कथमिह सहे शङ्कर विभो तवाधीनम् कृत्वा मयि निरपराधे कुरु कृपाम् करोमि त्वत्पूजाम् सपदि सुखदो मे भव विभो विधित्वम् विष्णुत्वम् दिशसि खलु तस्याः फलमिति पुनश्च त्वाम् दृष्टुम् दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदम् कथमिह सखे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणाम् कल्पान् क्षणमिव विनेष्यामि सुखदः स्तवैर्ब्रह्मादीनाम् जय जय वचोभिर्नियमिनाम् गणानाम् केलिभिर्मदनकलमहोक्षस्य ककुती स्थिरम् नीलग्रीवम् त्रिनयनमुमाश्लिष्टवपुषम् कदा त्वाम् पश्येयम् करधृतमृगम् खण्डपरशुम् कदा वा त्वाम् दृष्ट्वा गिरिश तव भव्याङ्घ्रियुगलम्
गृहीत्वा हस्ताभ्याम् शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्नाय स्फुटजलजगन्धान् परिमलान् अलभ्याम् ब्रह्माद्यैः मुदमनुभविष्यामि हृदये करस्थे हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भुजा अमरसुरभि चिन्तामणिगणे शिरस्थे शीतांशौ चरणयुगलस्थे खिलशुभे कमर्थम् दास्येऽहम् भवतु भवदर्थम् मम मनः सारूप्यम् तव पूजने शिवमहादेवेति सङ्कीर्तने सामीप्यम् शिवभक्तिदुर्यजनता साङ्गत्य सम्भाषणे सालोक्यम् च चराचरात्मकतनु ज्ञाने भवानीपदे सायुज्यम् मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम् त्वत्पादाम्बुजमर्चयामि परमम् त्वाम् चिन्तयाम्यहम् त्वामीशम् शरणम् व्रजामि वचसा त्वामेव याचे विभो वीक्षाम् मे दिशि चाक्षुषीम् सकरुणाम् दिव्यैश्चिरम् प्रार्थिताम् शम्भो लोकगुरो मदीयमनसः सौख्योपदेशम् कुरु वस्त्राद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्नवचने बर्हिर्मुखाध्यक्षता पात्रे काञ्चन गर्भास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषाम् करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नाळम् वा परमोपकारकमिदम् त्वेकम् पशूनाम् पते पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुम् सर्वामर्त्यपलायनौषधमतिज्वालाकरम् भीकरम् निक्षिप्तम् गरलम् गलेन गलितम् नोद्गीर्णमेव त्वया ज्वालोग्रः सकलामरातिभयतः श्वेलः कथम् वा त्वया दृष्टः किञ्च करे धृतकरले किम् पक्वजम्बूफलम् जिह्वायाम् निहितश्च सिद्धगुटिका वा कण्ठदेशे भृतः किम् ते नीलमणिर्विभूषणमयम् शम्भो महात्मन्वद नालम् वा सकृदेव देव भवतः सेवानदिर्वानुतिः पूजा वा स्मरणम् कथा श्रवणमव्यालोकनम् मादृशाम् स्वामिन्नस्थिर देवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयम् सदा किं ब्रूमस्तव साहसम् पशुपते कस्यास्ति शम्भो भवत् धैर्यम् चेदृशमात्मनस्थितिरियम् चान्यै कथम् लभ्यते ब्रश्यद्देवगणम् त्रसन्मुनिगणम् नश्यत्प्रपञ्चम् लयम् पश्यन्निर्भय एक एव विहरति आनन्दसान्द्रो भवान्
योगक्षेमधुरन्धरस्य सकलः श्रेयप्रदोद्योगिनो दृष्टादृष्टमदोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे शाम्बतवाङ्घ्रिपल्लवयुगम् संस्थाप्य संवित्फलम् सत्वं मन्त्रमुदीरयन् निजशरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरम् कल्याणमापादयन् आम्नायां बुद्धिमादरेण सुमनः सङ्घासमुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमता नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिप्रसन्नः शिवः सोमः सद्गुणसेवितो मृगधरः पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेत् आनन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसाम् वृत्तिस्तथा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम् कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते दीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवस्य चरिताम्बोराशिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेश भीतिः कुतः पापोत्पादविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननदिप्रदक्षिण सपर्यालोकनाकर्णने जिह्वाचित्तशिरोऽङ्घ्रिहस्तनयनः श्रोत्रैरहं प्रार्थितो मामाज्ञापय तन्निरूपय मुहुः मामेव चः गाम्भीर्यं परिखाबलं घनधृतिः प्राकार उद्यद्गुणः तोमश्चाप्तबलं गणेन्द्रियचयो द्वाराणि देहे स्थितः विद्यावस्तु समृद्धिः इत्यखिल सामग्री समेते सदा दुर्गादिप्रियदेव मामकमनो दुर्गे निवासं कुरु आगच्छ त्वम् इतस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्नादिकिरातमामकमनः कान्तारसीमान्तरे
वर्तन्ते बहुशो मृगामदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि करलग्नमृगः करेन्द्रवङ्गो गणशार्दूलविकण्डनोस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः चन्द्रस्वाकिशिकान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनिकेतभेदिनी सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यजवृथा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगळी नीले विहारं कुरु आकीर्णे नखराजिकान्तिविभवैः उद्यत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनिहृद् आरामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रबालश्रिताः दीप्यन्ते गुणकोरक जपवचः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयम् सुरमुनिस्वान्ताम्बुजाताश्रयम् स्वच्छं सद्विजसेवितं कलुषकृत् सद्वासनाविष्कृतम् शम्भुध्यानसरोवरम् व्रजमनो हंसावतंसस्थिरम् किं क्षुद्राश्रयपल्वलभ्रमण सञ्जातश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्बोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमवनपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भ विजृम्भितम् श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिरामम सकृत् सद्वासनाशोभितम् भोगीन्द्राभरणम् समस्तसुमनः पूज्यम् गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गम् शिवालिङ्गितम् भृङ्गीच्चाटनोत्कटः कलिमतग्राही स्फुरन्माधव आह्लादो नादयुतो महासितवपुः पञ्चेषु नाचाद्र्यतः सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विगरताम् श्रीशैलवासी विभुः
कारुण्यामृतवर्षिणम् घनविपद्ग्रीष्मच्छिदाकर्मठम् विद्या सस्यफलोदयाय सुमनः संसेव्यमिच्छाकृतिम् नृत्यद्भक्तमयूरमद्रिनिलयम् चञ्चज्जडामण्डलम् शम्भो वाञ्छति नीलगन्धर सदा त्वाम् मे मनश्चादकः आकाशेन शिखी समस्तफणिनाम् नेत्राकलापीनता अनुग्राही प्रणवोपदेशनिनदैः केगीलियोगीयते श्यामाम् शैलसमुद्भवाम् घनरुचिम् दृष्ट्वा नटन्तम् मुदा वेदान्तोपवने विहाररसिकम् तम् नीलकण्ठम् भजे सन्ध्याधर्मदिनात्ययो हरिहराधारप्रभूतानक ध्वानो वारिदगर्जितम् द्विशताम् दृष्टिच्छटा चञ्चला भक्तानाम् परितोषबाष्पविततिः वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवम् विजयते तम् नीलकण्ठम् भजे आद्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिलयोगिभिः सुरगणैः येयाय मायाविने सम्यक्ताण्डव सम्भ्रमाय जडिने सेयम् नतिः शम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकल आम्नायान्तसञ्चारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयम् नतिः शम्भवे नित्यम् सोदरपोषणाय सकलान् उद्दिश्य वित्ताशया व्यर्थम् पर्यटनम् करोमि भवतः सेवाम् न जाने विभो मज्जन्मान्तरपुण्यपाकबलः त्वम् सर्वान्तरः तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहम् एको वारिजबान्धवः क्षितिनभो व्याप्तम् नमो मण्डलम् भित्त्वा लोचनगोचरोऽपि भवति त्वम् कोटिसूर्यप्रभः वेद्यः किन्न भवस्य हो घनतरम् कीदृङ्गवेन्मत्तमः तत्सर्वम् व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसः पद्मवनम् समिच्छति यथा नीलाम्बुदम् जातकः कोकः कोकनदः प्रियम् प्रतिदिनम् चन्द्रम् चकोरस्तथा चेतो वाञ्छति मामकम् पशुपते चिन्मार्गमृग्यम् विभो गौरीनाथ भवत्पदाब्जयुगलम् कैवल्यसौख्यप्रदम् रोदस्तोयघृतश्रमेण पथिकः छायाम् तरोर्विष्टितः भीतस्वस्थगृहम् गृहस्थमतिथिः दीनः प्रभुम् धार्मिकम् दीपम् सन्तमसाकुलश्च शिखिनम्
शीतावृतस्त्वम् तथा चेतः सर्वभयापहम् व्रजसुखम् शम्भोः पदाम्बोरुहम् अङ्कोलम् निजबीजसन्ततिरयस्कान्तोपलम् सूचिका साध्वीनैज विभुम् लताक्षितिरुहम् सिन्धुः सरिद्वल्लभम् प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दाश्रुभिरातनोति पुलकम् नैर्मल्यतश्चादनम् वाचा शङ्खमुखे स्थितैश्च जठरा पूर्तिम् चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षाम् भवद्भावना पर्यङ्गे विनिवेश्य भक्तिजननी भक्तार्भकम् रक्षति मार्गावर्तितपादुका पशुपतेः अङ्गस्य कूर्चायते कण्डूषाम्बुनिषेचनम् पुररिपोः दिव्याभिषेकायते किञ्चिद्भक्षितमांसशेषकबलम् नव्योपहारायते भक्तिः किम् न करोत्यहो वनचरो भक्तावतंसायते वक्षस्ताडनम् अन्तकस्य कठिनापस्मारसंवर्धनम् भूभृत्पर्यटनम् नमः सुरशिरः कोटीरसङ्घर्षणम् कर्मेदम् मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणम् शम्भो सदाङ्गीकुरु वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जरः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनम् कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृता श्लेषम् भवानीपते मच्चेतस्तव पादपद्मभजनम् तस्येह किम् दुर्लभम् क्रीडार्थम् सृजसि प्रपञ्चमखिलम् क्रीडामृगास्ते जनाः यत्कर्माचरितम् मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणम् मचेष्टितम् निश्चितम् तस्मान्मामकरक्षणम् पशुपते कर्तव्यमेव त्वया बहुविधपरिदोषबाष्पपूर स्फुटपुलकाङ्किकचारुभोगभूमिम् शिरपदफलकाङ्क्षि सेव्यमानाम् परमसदाशिवभावनाम् प्रपद्ये अमितमुदमृतम् मुहुर्मुहुर्वन्ती विमलभवत्पदगोष्ठमावसन्ती सदय पशुपते सुपुण्यपाका मम परिपालय भक्तिधेनुमेकाम् जठरा पशुता कलङ्किता कुटिलचरत्वम् च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य नास्मि किम् पात्रम् अर्हसि रगसि स्वतन्त्रबुद्ध्या वरिवसितुम् सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे जगदधिको गिरिराजशेखरोऽस्ति आरूढभक्तिगुणकुञ्चितभावचाप युक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपून् विजयी सुधीन्द्रः सानन्दमावगति सुस्थिरराजलक्ष्मीम् ज्ञानाञ्जनेन समवेक्ष्य तमः प्रवेशम् विदित्वा महाबलिभिरीश्वरनाममन्त्रैः
दिव्याश्रितम् भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिवते कृतार्थाः भूतारतामुदवहद्यतपेक्षया श्री भूतार एव किमतः सुमते लभस्व केदारमाकलितमुक्तिमहौषधीनाम् पादारविन्दभजनम् परमेश्वरस्य आशापाशक्लेशदुर्वासनादि वेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दम् चेतः पेटीम् वासिताम् मे तनोतु कल्याणिनम् सरसचित्रगतिम् सवेगम् सर्वेङ्गितज्ञमनघम् ध्रुवलक्षणाढ्यम् चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगताम् वृषभाधिरूढ भक्तिर्महेशपदपुष्करमावसन्ति कादम्बिनीव कुरुते परितोषवर्षम् सम्पूरितो भवति यस्य मनस्तटाकः तज्जन्म सस्यमखिलम् सफलम् च नान्यत् बुद्धिस्थिरा भवितुमीश्वरपादपद्म सक्तावधूरुविरहीव सदा स्मरन्ति सद्भावना स्मरण दर्शन कीर्तनादि सम्मोहितेव शिवमन्त्रजपेन विन्दे सदुपचार विधिष्वनुबोधिताम् सविनयाम् सुहृदम् सदुपाश्रिताम् मम समुद्धर बुद्धिमिमाम् प्रभो वरगुणेन नवोढवधूमिव नित्यम् योगिमनः सरोजदल सञ्चारक्षमस्त्वत्क्रमः शम्भो तेन कथम् कठोरयमराट् वक्षः कवाटक्षतिः अत्यन्तम् मृदुलम् त्वदङ्घ्रियुगलम् हामे मनश्चिन्तयति एतल्लोचनगोचरम् कुरु विभो हस्तेन संवाहये येष मनोस्य कठिनम् तस्मिन्नटानीतिमत् रक्षायै गिरिसीम्नि कोमलपद न्यासः पुराभ्यासितः नो चेद्दिव्यगृहान्तरेषु सुमनस्तल्पेषु वेद्यादिषु प्रायः सत्सु शिलातलेषु नटनम् शम्भो किमर्थम् तव कञ्चित्कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चिद्ध्यानसमाधिभिश्च नदिभिः कञ्चित्कथाकर्णनैः कञ्चिदवेक्षणैश्च नुतिभिः कञ्चिद्दशामीदृशी यः प्राप्नोति मुदा त्वदर्पितमना जीवन् स मुक्तः खलु बाणत्वम् वृषमत्वमर्धवपुषा भार्यात्वमार्यापते घोणित्वम् सखिता मृदङ्गवहता चेद्यादिरूपम् ददौ त्वत्पादे नयनार्पणम् च कृतवान् त्वद्देहभागो हरिः पूज्यात्पूज्यतरः स एव को वा तदन्योऽधिकः जननमृतियुतानाम् सेवया देवतानाम् न भवति सुकलेशः संशयो नास्ति तत्र अजनिम् अमृतरूपम् साम्बमीशम् भजन्ते यैह परमसौख्यम् ते हि धन्या लभन्ते शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणधुर्याम् बुद्धिकन्याम् प्रदास्ये सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदयगेः सर्वदा संवसत्वम् जलधिमथनदक्षो
नैव पातालभेदी न च वनमृगयायाम् नैव लुब्धः प्रवीणः अशनकुसुमभूषा वस्त्रमुख्यां सपर्याम् कथय कथमहं ते कल्पयामि इन्दुमौळे पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे पक्षित्वं न च वाकिटित्वमपि न प्राप्तं मया दुर्लभम् जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा अशनं करलं फणीकलापो वसनं चर्म च वाहनं महोक्षः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि यदा कृताम्बो निधिसेतुबन्धनः करस्थलादकृतपर्वताधिपः भवानि ते लङ्घितपद्मसम्भवः तदा शिवार्चास्तव भावनक्षमः नदिभिर्नुदिभिस्त्वमीश पूजा विधिविद्यानसमाधिभिर्न तुष्टः धनुषा मुसलेन चाश्मभिर्वा वदते प्रीतिकरं तथा करोमि वचसा चरितं वदामि शम्भो अहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि आद्या विद्या हृद्गदा निर्गदासीत् विद्या हृद्या हृद्गदा त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तेर्भाजनं राजमौळे दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तं गौरीश मामिह समुद्धर सत्कटाक्षैः सोमकलाधरमौळे कोमलघनगन्धरे महामहसि स्वामिनि गिरिजानाथे मामकहृदयं निरन्तरं रमताम् सारसना ते नयने तावेव करौ स एव कृतकृत्यः यायेयौ यो भर्गम् वदति क्षेते सदार्चत स्मरति अतिमृदुलौ मम चरणौ अतिकठिनं ते मनो भवानीश इति विचिकित्सां सन्त्यज कथमासीद्गिरौ तथा प्रवेशः वीर्याङ्कुशेन निवृतं रभसादकृष्य भक्तिशृङ्खलया पुरहरचरणालाने हृदयमदेवं वदान छिद्यन्त्रैः प्रचरत्यमितः प्रगल्भवृत्त्या मदवानेश मनः करीगरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्थानुपदं दृढं नयामुम् सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयाम् द्योतमानार्थरेखाम् कल्याणीं देवगौरी प्रिय मम कविता कन्यकां त्वं गृहाण
इदं ते युक्तं वा परमशिवकारुण्यजलधे गदौ तिर्यग्रूपम् तव पदशिरोर्दर्शनधिया हरिर्ब्रह्मानलोतौ दिवि भुवि चरन्तौ श्रवयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहं प्रवच्मि न मृषा एवा विरिञ्चादयः स्तुत्याणां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्याग्रविचारणप्रकरणे धानातुषस्तोमवत् दूतास्त्वां विदुरुत्तमोत्तमफलम् शम्भो भवत्सेवकाः